श्री गुरुभ्यो नमः। श्रीलक्ष्मी रमणं नवमी गौरी रमणरूपिणं स्फोट रूपं यतः सर्वं जगदेतद्विवर्तते। भूषणसारः लकारार्थ निर्णयः। दर्पण व्याख्या। क्रियानामेयम् इति भाष्ये सासावनुमानगम्या इति शेषः। मूलं किमस्ति? क्रियानामेयमत्यन्तापरदृष्टा पूर्वापरीभूतावयवा न शक्या पिण्डीभूता निदर्शयितुं न शक्या या सासौ अनुमानगम्या इति शेषः। शेषः इत्युक्ते इति एतानि शब्दानि अथवा एतद्वाक्यं तत्र योजनीयम् इत्यर्थः। अस्य योजन अनन्तरमेव तद्वाक्यं पूर्णं भवति इत्यर्थः। तस्य वाक्यस्य शेषभूतः अयम् इत्यर्थः। एवञ्च कथं क्रिया नाम इयम् अत्यन्तापरदृष्टा पूर्वापरीभूतावयवा पिण्डीभूता निदर्शयितुं न शक्या या सासौ। तर्हि यदि निदर्शयितुं न शक्या तर्हि कथं ज्ञानं भवति इत्युक्ते अनुमानगम्या। पश्यतु, अत्रापि कश्चन भेदः। केचन किं वदन्ति, तेन वाक्येन क्रियायाः ज्ञानमेव क्रियायाः दर्शनमेव न भवति इति केचन चिन्तयन्ति। अतः एव प्रत्यक्षं तस्याः दर्शनं न भवति, अपि तु अनुमानेन ज्ञातुं शक्यते इति एवं केचन किं चिन्तयन्ति, पिण्डीभूतत्वेन तस्याः दर्शनं न भवति, अवयवशः प्रत्यक्षं भवति इति चिन्तयन्ति। अवगतं वा? तर्हि अस्य वाक्यस्य इत्युक्ते इदानीं यत् वाक्यं मया पठितं तस्य अभिप्रायः अयं विद्यते, केनापि प्रकारेण क्रिया प्रत्यक्षीकर्तुम् अशक्या एव, अपि तु अनुमानगम्या। परन्तु मूले किं विद्यते? पिण्डीभूतायाः तस्याः इति विद्यते। पिण्डीभूतत्वेन एव तस्याः प्रत्यक्षं न भवति, अवयवशः तु तस्याः प्रत्यक्षं भवति इति मूले उक्तम्। अयं तावत् व्याख्याकारः तथा न सर्वथा सा अनुमानगम्या एव इतिवत् अभिप्रायः। पुनः व्यत्यासः इति क्रियानामेयमिति भाष्ये सासावनुमानगम्ये इति शेषः। सासावनुमानगम्या, सा असौ अनुमानगम्या। क्रिया साध्यत्वेन प्रतीयमाना। किञ्च अन्यः विषयः, वङ्क्तौ तावत् क्रिया नाम क्रिया इत्येव उक्तं, परन्तु क्रिया द्विविधा विद्यते। साध्यक्रिया सिद्धक्रिया इति द्विविधा विद्यते। साध्यक्रिया नाम का? सिद्धक्रियां स्वीकुर्मः। सिद्धक्रियाम् इत्युक्ते पश्यतु, तत्र पचति इति वदामः, पाकः इत्यपि वदामः। पचति इत्यत्रापि पच् धातुः विद्यते, पाकः इत्यत्रापि पच् धातुः विद्यते। उभयत्रापि विकलित्यनुकूलः पाकः इत्येव अर्थः, विकलित्यनुकूलव्यापारः इत्येव अर्थः। परन्तु पचति इत्यत्र पच् इत्युक्ते तस्मात् धातोः अर्थप्रतीतिः अन्यथा विद्यते। पाकः इत्यत्र पच् धातोः अर्थप्रतीतिः अन्यथा विद्यते। कथम् इत्युक्ते वदति, पश्यतु, पाकः इत्यत्र पाकः एकत्वम्, एकवचनं विद्यते, एकवचनस्य एकत्वम् अर्थः। पाकः इत्युक्ते प्रथमायाः कर्तृत्वम् अर्थः। पाकः इत्यत्र पुल्लिङ्गम् अर्थः। तर्हि सत्यं, तर्हि पाकः इत्यत्र पचधात्वर्थव्यापारे लिङ्गम् अपि अन्वेति, कारकम् अपि संख्या अन्वेति, कारकम् अन्वेति, तदनन्तरम् अन्यत् किं तदेव वा? एतत् सर्वम् अन्वेति इत्युक्ते पाकः
इत्युक्ते कथं प्रतीतिः भवति एकत्वविशिष्टः पुंस्त्वविशिष्टः कर्तृरूपः पाकः पाकाभिन्नः कर्ता एवं बोधः भवति परन्तु पचति इत्यत्र पचधात्वर्थव्यापारः तत्र तावत् पुंस्त्वस्य एकत्वस्य कर्तृत्वस्य च वा अन्वयः नास्ति एवं च यस्मिन् व्यापारे एतत् सर्वम् अन्वेति तादृशव्यापारः द्रव्यम् इव भाति इत्युक्ते यदि किञ्चित् द्रव्यं तर्हि द्रव्ये किं किम् अन्वेति द्रव्ये लिङ्गम् अन्वेति संख्या अन्वेति कारकम् अन्वेति एवञ्च लिङ्गसंख्या कारकाद्यन्वययोग्यत्वेन तत्र क्रिया विद्यते इति अङ्गीकर्तव्यं लिङ्गसंख्या कारकादि अन्वय योग्यत्वेन तत्र किं विद्यते संख्या विद्यते इति अङ्गीकर्तव्यं पाकव्यापारः योग्यत्वं व्यापार यदा तपः சொல்லிட்டானே புரியல நம்ம லிங்க संख्या कारकाद्यन्वय योग्यत्वं व्यापारे நாங்கள் संख्याன்னு சொல்லிட்டேனா சரி व्यापारे विद्यते एतदेव किमुच्यते कृदभिहितः भावः द्रव्यवत् प्रकाशते पाकः इत्यत्र कृत् प्रत्ययः घन्यते तेन अभिहितः यः भावः व्यापारः इत्युक्ते पुनः प्रतिपादितः पच्चित्यनेन यः व्यापारः प्रतिपादितः तमेव व्यापारं सामान्यतया प्रतिपादयति कृत् एवं च कृद् अभिहितः भावः द्रव्यवत् द्रव्यवत् इत्युक्ते किं तत्र एवं स्प्रष्टुं शक्नुमः वा इति तादृशद्रव्यवत्वं न लिङ्गसंख्याद्यन्वययोग्यत्वं लिङ्गसंख्याद्यन्वययोग्यतया प्रकाशते पचति इत्यत्र तथा न तस्य किं नाम सिद्धक्रिया इति नाम कस्य कृदन्तस्थले क्रियायाः सिद्धक्रिया इति नाम अत्र तावत् साध्यक्रिया इति नाम इदानीं क्रियानामेयम् अत्यन्तापरदृष्टा इति विद्यते किल तत्र का क्रिया ग्राह्या सिद्धक्रिया वा साध्यक्रिया वा इत्युक्ते सः वदति साध्यत्वेन प्रतीयमाना क्रिया साध्यत्वेन प्रतीयमाना क्रिया कथमस्ति अनुमानगम्या अत्यन्तापरिदृष्टा इत्यर्थः तर्हि सिद्धक्रिया तावत् अनुमानगम्या इति न वदति इति अभिप्रायः किं चिन्तयति इति उपरि पश्यामः इयं पचति इत्यादि व्यवहारविषयीभूता कुत्र अयं पचति इति वदामः सः तावत् प्रायः स्त्री एव पचति इति कृत्वा इयं पचति इति वदति इयं पचति इत्यादि व्यवहारविषयीभूता व्यवहारविषयीभूता का विद्यते काचन क्रिया यतः पूर्वापरीभूतावयवा पश्यतु किमर्थं वदति इत्युक्ते पश्यतु अयमपि पूर्वमेव अहं वदामि पचति इत्युक्ते तत्र अनेके अवान्तरव्यापाराः सन्ति परन्तु पाकः इत्युक्ते यद्यपि अनेके अवान्तरव्यापाराः भवितुम् अर्हन्ति तथापि तत्सर्वम् अनालोच्य पाकः इति कश्चन व्यापारः अस्माभिः स्वीक्रियते पचति इत्युक्ते अधिश्रयणम् अधश्रयणम् एतत् सर्वम् अवश्यं स्यात् तदानीमेव पचति इत्युक्ते साधु भवति किञ्च कालः विद्यते वर्तमानकालः इत्युक्ते केचन अवान्तरव्यापाराः भवेयुः वर्तमानकालः तावत् महान् कालः इत्युक्ते एकस्मिन् क्षणे इति न एकं क्षणम् आधारीकृत्य खण्डकालः तत्र न भवति एकं फलम् आधारीकृत्य एकः खण्डकाल अधिकरणकः व्यापारः न भवति प्रायः परन्तु पाकः इति यदा वदामः तदानीं तावत् अवान्तरव्यापाराणाम् अपेक्षां विना आलोचनां विना कश्चन व्यापारः तत्र स्वीक्रियते एवं च प्रकृते क्रियानामेयम् अत्यन्तापरदृष्टा इति विद्यते किल तत्र क्रियात्वेन सिद्धक्रियाग्रहणं मास्तु साध्यक्रियाग्रहणम् अस्तु अवगतं वा इयं पचति इत्यादि व्यवहारविषयीभूता सा एव क्रिया यतः पूर्वापरीभूता साध्यक्रियायामेव स्पष्टं विद्यते तत्र नैव भवति इति न साध्यक्रियायां तावत् पूर्वापरीभूता अवयवाः अवश्यं सम्भवन्ति
विवक्षायां विवक्षितत्वेन तेषां सम्भवः अस्ति। पूर्वापरीभूता क्रमिक अनेक व्यापार समूहात्मिका अनेक व्यापार समूह क्रमिक तस्मिन् दिने सः कश्चन अध्यापकः अपृच्छत् किल कथमिति कश्चन सः तावत् तद्देशानुरोधेन सर्वत्र पाकः इत्युक्ते प्रथमव्यापारः अधिश्रयणम् इदमः पाठनसमये मया उक्तं किल तदेव तस्मिन् कदाचित् अधिश्रयणं विना अन्यः अपि प्रथमव्यापारत्वेन विवक्षितः स्यात्। एवञ्च क्रमिक अनेकव्यापार समूहात्मिका अतः अत्यन्तापरदृष्टा परेण प्रत्यक्षप्रमाणेन अत्यन्तम् अदृष्टा अत्यन्त अपरदृष्टा इत्यस्य एवम् अर्थः इति वदति। परेण दृष्टा परदृष्टा अस्माभिः किमुक्तम् अत्यन्तापरिदृष्टा ममापि तथा पाठः स्मर्यते परन्तु अयम् अत्र किम् अपरिदृष्टा इति ब्राकेट् मध्ये विद्यते अपरदृष्टा इत्येव अस्तु इति व्याख्या कर्तुः अभिप्रायः। परेण दृष्टा परदृष्टा परेण इत्युक्ते प्रत्यक्षप्रमाणेन इति वदति। प्रमाणेषु परशब्दस्य उत्तमत्वम् अर्थः। प्रमाणेषु कः अत्यन्तम् उत्तमः उत्तमम् इत्युक्ते प्रत्यक्षमेव। एवञ्च परेण प्रत्यक्षप्रमाणेन अत्यन्तादृष्टा अत्यन्तशब्दस्य दृष्टा इत्यत्र अन्वयः। प्रत्यक्षप्रमाणेन अत्यन्तम् अदृष्टा न शक्यते का क्रिया ननु अहं तावत् केवलम् अधिश्रयणं दृष्टवान् केवलम् अधश्रयणं दृष्टवान् इत्युक्ते पिण्डीभूतत्वेन दर्शनं न भवति इति भवति। अथवा एतन्मते अवयवस्यापि दर्शनं न भवति अनुमानगम्या एव। कथम् इत्युक्ते पश्यतु तत्रापि हस्तः तत्र चलन्तं हस्तं पश्यति साक्षात् हस्तं त्यक्त्वा क्रियां न पश्यति। एवञ्च अत्र विद्यमानः हस्तः एवं चलति इति कृत्वा तत्र कश्चन व्यापारः विद्यते इति अनुमीयते। यथा वा धूमं दृष्ट्वा वह्नि अनुमानं तद्वत् हस्तस्य अत्र आगमनं दृष्ट्वा हस्तनिष्ठ अवस्थान्तरं दृष्ट्वा हस्तनिष्ठम् अवस्थान्तरं दृष्ट्वा तत्र चलनक्रिया विद्यते इति अनुमीयते। क्रिया नाम अनुमानगम्या अनुमानप्रकारः। पर्वतो वह्निमान् धूमान् इतिवत् हस्तः क्रियावान् अवस्थान्तरवत्वात् इत्येवं वक्तव्यं अनुमानं। प्रत्यक्षप्रमाणेनात्यन्तम् अदृष्टा तज्जन्यज्ञानविषया इति यावत् तज्जन्यज्ञानाविषया प्रत्यक्षप्रमाणजन्यज्ञान अविषया। प्रत्यक्षप्रमाणम् इत्युक्ते चक्षुः गृह्यताम् तस्मात् इन्द्रियं प्रत्यक्षं प्रमाणम् इति किल स्पष्टं विद्यते। अतः चक्षुरिन्द्रियेण द्रष्टुं योग्यान अथवा किं त्वचा इन्द्रियेण त्वगिन्द्रियेण द्रष्टुमिति वा त्वगिन्द्रियेण ज्ञातुं योग्यान श्रोत्रेन्द्रियेण ज्ञातुं योग्या न क्रिया अवगतं। घ्राणेन्द्रियेण ज्ञातुं योग्या न अंजु சொல்லிட்டனா இது நாக்கு சொல்லியா ரசனேந்திரியேன ज्ञातुं योग्यान रसनेन्द्रियं न जिह्वेन्द्रियं तज्जन्य ज्ञानाविषया इति यावत् तावच्च साकल्ये इत्युक्ते सारः इत्यर्थः इति यावत् इदाण्डा पुड्रा அப்படின்னு சொல்லியா அந்த அர்த்தத்துல யாவத் इत्युक्ते संपूर्णः अर्थः न अर्थம்। पिण्डीभूतेति अवयवानाम् आशु विनाशित्वेन पिण्डस्यैव अभावात् इति भावः। किमर्थम् इदानीं तत्र मृदः सन्ति मृत्तिकाः सन्ति तासां मृत्तिकानां तावत् लिङ्गरूपेण पिण्डिकाकरणं सम्भवति किल
रामेश्वरक्षेत्रे भवति किल सेतो सैकतलिङ्गेन नष्टं मे ताम्रभाजनम् इति वर्तते किल या कश्चन तावत् सर्वे स्नातुं गताः तत्र जानाति वा स्नातुं गताः तत्र अयमपि कश्चन गतः अस्य निकटे ताम्रपात्रादिकं विद्यते अनुष्ठानाद्यर्थं बहूनि पात्राणि ताम्रपात्रादीनि बहुमूल्यानि पात्रादीनि तत् एकाकी गतः अयं स्नानं कर्तव्यं बहु जनसम्मर्दः विद्यते स्नानकरणपर्यन्तं कथं वा एतत् सर्वम् अहं कुत्र निक्षिपामि इति चिन्तितवान् बहिः यदि निक्षिपामि स्नात्वा आगमनानन्तरम् अन्यः कश्चन गृहीत्वा गच्छेत् अतः तावत् एवं करोमि इति भूमिखननं कृत्वा खनित्वा तस्य अधः एतत् सर्वं निक्षिप्तवान् निक्षिप्य उपरि तावत् पूरितवान् मृद्भिः मृद्भिः पूरितवान् तदनन्तरम् अस्य संशयः आगतः यदि स्नात्वा प्रत्यागमिष्यामि मम भाजनानि कुत्र निक्षिप्तवान् इति अहमेव ज्ञातुं न पारयामि किल इति तर्हि किं वा करोमि इति तत्र एकसैकतलिङ्गं कृतवान् सैकतलिङ्गं यदि करिष्यामि किमर्थम् इत्युक्ते सैकतपर्वतं यदि करिष्यति तर्हि कोऽपि तत्र विनाशयेत् लिङ्गम् इत्युक्ते न विनाशयेत् अतः लिङ्गं कृत्वा स्नानार्थं गतवान् दूरतः कश्चन एतत् सर्वं पश्यन् आसीत् सः चिन्तयति एवं कश्चन वेदः विद्यते काचन स्मृतिः विद्यते सम्प्रदायः विद्यते एवञ्च भूमिं खनित्वा एतत् सर्वं निक्षिप्य लिङ्गं कृत्वा एव गन्तव्यम् इति एवं स्नातुं गतवान् किल एतत् दृष्ट्वा सोऽपि तथा कृतवान् तं दृष्ट्वा सर्वेपि कृतवन्तः अयं स्नात्वा प्रत्यागतवान् तदानीम् अस्य किं लिङ्गं तस्य लिङ्गं किं कुत्र पात्रं निक्षिप्तम् इति तावत् न ज्ञातं तेन सः वदति गतानुगतिकः लोकः गतानुगतिकः यत् गतं विद्यते तत् प्रति अनुगतिः विद्यते लोकस्यापि गतानुगतिः गतम् अनुगतिः गतानुगतिः अस्य अस्ति इति गतानुगतिकः लोकः गतानुगतिकः पारमार्थिकः लोकः न लोकः पारमार्थिकः सेतौ सैकतलिङ्गेन नष्टं मे ताम्रभाजनम् அது எதுக்காக இது வந்தது அப்போ அவயவானாம் ஆசுவினாசித்வேன पिण्डशब्देन सह स्मृतः एकसम्बन्धिज्ञानं पिण्डः इत्युक्ते पिण्डः सैकतपिण्डः लिङ्गपिण्डः इति मया उक्तं तर्हि तद् आगतं पिण्डस्यैव अभावात् किमर्थं पिण्डीभूतत्वेन इत्युक्ते अवयवाः यथा वा स्फोटविषये वर्णाः नश्यन्ति इति कृत्वा वर्णसमुदायः न भवति इत्युक्तं तद्वत् क्रिया अवयवाः अवान्तरक्रियाः नश्यन्ति इति कृत्वा पिण्डीभावस्य अवकाशः एव नास्ति अवयवानाम् आशुविनाशित्वेन पिण्डस्यैव अभावात् इति भावः तदनन्तरम् अन्यः ननु तर्हि तस्यां किं प्रमाणम् अत आह तस्याम् इत्युक्ते क्रियायां तर्हि लोकः क्रियाम् इति कञ्चन पदार्थमादाय लोकव्यवहारः एव न स्यात् पाकाद विषयத்தை வச்சு व्यवहारं பண்ணிவிடானே அப்ப क्रिया इति काचन लोके अत्यन्तम् अपरिदृष्टः इत्युक्ते तर्हि कथं वा तदादाय एतत् सर्वम् इति वदति व्यवहारः ननु तर्हि तस्यां किं प्रमाणम् अतः आह साक्षात् सः वदति किं वदति किं वदति साक्षात् करोमि जनपद तस्याः अतीन्द्रियत्वेन शक्यं पिण्डीभूतायाः तस्याः अवयवशः साक्षात् करोमि इति प्रतीतिविषयत्वसम्भवात् एवञ्च अवयवशः साक्षात् करोमि प्रथमं तावत् किम् अधिश्रयणं दृष्टवान् तदनन्तरं चुल्युपरि निधानं दृष्टवान् ततः तण्डुलप्रक्षेपं दृष्टवान् एवं चालनं दृष्टवान् उद्घट्टनं दृष्टवान् एवं रीत्या अवयवशः प्रतीतिः भवति प्रत्यक्षमिति न उक्तम् अवयवशः प्रतीतिविषयत्वं भवति विक्लित्यादिरूपकार्यानुमेया इति अवगतं वा साक्षात् करोमि इत्युक्ते तत्रापि साक्षात् करोमि इति शब्दस्य अयमर्थः साक्षात् इत्युक्ते प्रत्यक्षविषयं करोमि तथा न अनुमानविषय इत्येव अर्थः साक्षात् करोमि इत्यस्य कः अर्थः अनुमानविषयां करोमि
अतीन्द्रियत्वेन परोक्षे इत्यव्यावर्तकम् इति शङ्क्यं पिण्डीभूतायाः निदर्शयितुम् अशक्यत्वेपि अवयवशः साक्षात् करोमि। पश्यतु अस्माभिः किं चिन्तितम् अवयवशः साक्षात् करोति इत्युक्ते अवयवशः वस्तुतः प्रत्यक्षीकरोति इति उक्तं। तथा न तत्र अनुमानविषया एव भवति। अनुमानं कथम् इत्युक्ते फलं दृष्ट्वा अनुमीयते तद्वदति। विक्लित्यादिरूप कार्यानुमेया कार्यात् कारणानुमानः कारणानुमानम् अवगतं वा। एवञ्च साक्षात् करोमि इति प्रतीतिविषयत्वम् इत्युक्ते अनुमितिरूप प्रतीतिविषयत्वम् इत्यर्थः। प्रत्यक्षप्रतीतिविषयत्वं प्रतीतिः अनेकधा विद्यते किल। प्रत्यक्षप्रतीतिः अनुमितिप्रतीतिः उपमितिप्रतीतिः शाब्दप्रतीतिः इति एतत् सर्वं विद्यते। अन्यथा इत्युक्ते एवं कदापि प्रतीतिविषयत्वमेव नास्ति इति अङ्गीकृते। अन्यथा क्रियायाः अवयवशोऽपि साक्षात्कार अनभ्युपगमे अवयवशः साक्षात्कारशब्दस्यापि अर्थः अन्यथा कृतः। तत् कथं ज्ञायते। विक्लित्यादिरूपकार्यानुमेय इति व्याख्यां दृष्ट्वा पश्यतु। यदि एवं व्याख्या नास्ति तर्हि अहमपि किं वदिष्यामि साक्षात् करोमि तथा एव अहं वदिष्यामि। परन्तु एतद्वाक्यं दृष्ट्वा अनुमानगम्या एव इति निश्चीयते। तदनन्तरं यदि आलोचयामः तत् सत्यमेव इत्युक्ते हस्तं पश्यामः हस्तं त्यक्त्वा क्रियां न पश्यामः वयं। क्रियायाः अवयवशोऽपि साक्षात्कारानाभ्युपगमे इत्यर्थः। प्रतिभाति कुत्र दर्शनकर्मथा न स्यादिति प्रतिभाति इति सः वदति ग्रन्थकारः। यदि एवं सर्वथा साक्षात्कारः नास्ति अथवा क्रियासाक्षात्कारः नास्ति अथवा साक्षात्कारविषयत्वं क्रियायां यदि नास्ति तर्हि पश्यमृगो धावति इत्यत्र भाष्यकारः किम् अभिप्रयति। मृगस्य धावनं पश्यामि धावन्तं मृगं पश्यामि इति न मृगस्य धावनं पश्यामि इत्येव अभिप्रेतः अर्थः तत्र। प्रतिभाति उक्तार्थः एव अस्मद्बुद्धिविषयो भवति इत्यर्थः। எனக்கு அப்படிதான்ப்பா தெரியுதுன்னா भाति इत्यस्य उक्तार्थः एव अस्मद्बुद्धिविषयः भवति। अस्मद् मम मद्बुद्धिविषयः इति स्वीकुरु। सरि अस्माकमपि तथैव। ननु क्रियावयवाः अपि क्रियावद् अतीन्द्रियाः एव। यथा पश्यतु सः वदति पूर्वमेव अस्माभिः इदानीं दृष्टं न केवलं क्रियायाः क्रियाविषये एव अस्माभिः बहु वादः कृतः। पिण्डीकरणम् अशक्यं पिण्डीकरणस्य अशक्यत्वात् सम्पूर्णक्रियायाः दर्शनम् अशक्यम् इतिवत् अस्माभिः भाषितं। तथा न समूहक्रियायाः यथा वा दर्शनं न भवति तथा अवयवक्रियायाः अपि दर्शनं न भवति। ननु क्रियावयवाः अपि क्रियावद् अतीन्द्रियाः एव। क्रियायाः ये अवयवक्रियाः ताः अपि अतीन्द्रियाः एव। यथा पचेः उदकसेचनादयः अवयवाः तथा तेषामप्यवयवाः तेपि समूहरूपेणैव धातुवाच्याः। सः वदति पचेः उदकसेचनादयः अवयवाः तथा तेषामप्यवयवाः तेपि समूहरूपेणैव धातुवाच्याः। पश्यतु अन्योपि विषयः एवं तस्य अनवस्था एव वस्तुतः। पश्यतु अनवस्था एव। अहम् एकम् उदाहरामि। वयं सर्वेपि इदानीं प्राचीनकाले कथम् आसीत् इत्युक्ते एका विनाडिका इति आरम्भः। एका विनाडिका इत्युक्ते तत्र 24 करेक्टाக சொல்லணும்னா एका नाडिका इत्युक्ते तत्र 24 निमेषाः भवेयुः। नाडिके ಇಲ್ಲ तर्हि एका विनाडिका इत्युक्ते तर्हि 24 क्षणाः भवेयुः प्रायः இல்லையா 24 क्षणಗಳು। तर्हि प्राचीनकाले एका विनाडिका इत्येव
कालस्य आरम्भः तत्रैव ततः पूर्वं किं वदति अक्षिनिकोचः स्वस्थस्य पुरुषस्य यः अक्षिनिकोचार्थम् एवं च तत्र नेत्रम् उन्मीलितं विद्यते किञ्चित् कालानन्तरं निमीलनं करोति निमीलयति तदर्थं यावान् कालः विद्यते तस्मात् कालादारभ्य एव कालस्य गणनं भवति इदानीम् अस्माभिः किं क्षणः लवः निमिषः कालः कला काष्ठा मुहूर्तः यामः अहोरात्रं मासः पक्षः मासः अयनं ऋतुः संवत्सरः युगः कल्पः मन्वन्तरः प्रलयः महाप्रलयः इतिवत् गच्छन्ति कालाः परन्तु क्षणः अस्माकम् इदानीम् आधुनिकरीत्या पश्यामः 1 सेकेण्ड् इति वदामः एवञ्च अस्माकं तावत् 1 सेकेण्ड् एव किल तदनन्तरं तावत् छात्राः तदपि न जानन्ति ते तावत् 1 मिनिट् इति जानन्ति परन्तु 1 मिनिट् इत्युक्ते तत्र अवान्तरकालाः कति सन्ति 60 सन्ति परन्तु तदेव वा ततः नीचैः किमपि नास्ति वा बहु अस्ति अस्माभिः तावत् गणनं न क्रियते तावदेव 1 इदानीम् आधुनिकरीत्या यदि पश्यामः मैक्रो सेकेण्ड् इति वदन्ति किल कुत्र वयं द्रष्टुं शक्नुमः ओलिम्पिक्स् मध्ये तदपि राकेट् प्रेषणसमये पश्यामः यदि पश्यामः तदानीं तावत् 100 संख्याः गच्छन्ति शताधिक पश्यामः किल तत्र डिस्प्ले बोर्ड मध्ये वयं पश्यन्तः एव स्मः तथापि तत्र संख्याः कदा इयं संख्या कदा प्रथमसंख्या कदा गता द्वितीयसंख्या कदा गता इति न ज्ञातुं तर्हि एतेन अनुमानेन किम् अस्माभिः ज्ञेयम् इत्युक्ते मैक्रो सेकेण्ड् विद्यते किल ततोपि न्यूनकालः अवश्यं भवेयुः इदानीम् अस्माकं समीपे मैक्रो सेकेण्ड् तत्र परिमाणार्थमेव यन्त्रं विद्यते ततोपि नीचैः परिमातुं यन्त्रं नास्ति प्राचीनकाले यथा वा नासीत् तद्वत् इदानीम् एतदेव तर्हि इतोपि सूक्ष्मतया इति गन्तुं प्रयत्नं कुर्मः स्यादेव किल स्युः एव किल खण्डकालाः भवन्ति वा न वा यथा वा वेदाध्ययनं नित्यं गुरुबध्ययनपूर्वकात् अधुनाध्ययनं यथा इति यथा वा अनुमानं तद्वदेव अत्रापि अनुमानं भवति तद्वत् पाकः इत्युक्ते विकलित्यनुकूलः पिण्डीभूतः कश्चन गृह्यते तदनन्तरं तत्र वयं किं वदामः अवान्तरव्यापाराः अधिश्रयनं चुल्युपरिधानं तण्डुलप्रक्षेपः इति सर्वं वदामः किल अधिश्रयणम् इति वदामः किल सम्पूर्णस्य अधिश्रयणम् अवान्तरकालः अधिश्रयणेपि अवान्तरव्यापाराः भवेयुः அதை தூக்கி வைக்கிறதுனா நீ வந்து அந்த சினிமாவில் இருக்க மாதிரி நீ வந்து ஸ்லோ போட்டு பாரு அது பேர் மோஷன் போட்டு பாரு ஸ்லோ மோஷன் போட்டு பாரு டக் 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 டக்னு வரும் அப்போ என்னென்னா अवान्तरव्यापानामपि अवान्तरव्यापाराः बहवः सन्ति एवञ्च तान् अवान्तरव्यापारान् आदाय एकत्वेन आदाय अधिश्रयणम् इति वयं व्यवहरामः एतादृश अधिश्रयणम् अधश्रयणम् इति एतत् सर्वं समूहीकृत्य वयं पाकः इति वदामः इति वदति पश्यतु यथा पचेः उदकसेचनादयः अवयवाः उदकसेचनमपि पचधातोः एकः अवयवः तथा तेषामपि अवयवाः उदकसेचनादीनामपि अवयवाः तेपि समूहरूपेणैव धातुवाच्याः इत्युक्ते किमर्थं वदति इत्युक्ते कश्चन एवम् आरब्धवान् मनवाळः वीरुधं पचति मनवाळः वृक्षं पचति वृक्षं पचति किमर्थः इत्युक्ते नो पाचकः पचति इत्यत्र विकलित्यनुकूलव्यापारः इति वदामः किल तत्र जलसेचनं करोति वा न वा पाचकव्यापारः एवञ्च जलसेचनरूपम् अर्थं पच् इति धातुः तत्र वदति वा न वा तदेव जलसेचनं मनवाळः वृक्षे करोति तर्हि मनवाळः
वृक्षं पचति इत्यपि वक्तुं शक्नुमः इति कश्चन पृच्छति। एवं रीत्या खण्डव्यापाराः यदा एकस्यां समूहक्रियायां सन्ति तर्हि तेषां वाचकत्वं कुत्र अस्ति? तस्मिन् धातुः अस्ति इति कृत्वा सः धातुः केवलं तस्मिन् अर्थेपि प्रयोक्तुं शक्यते किल। यथा वा अन्यत्र वयं वदामः समुदाये प्रवृत्तानां शब्दानाम् अवयवे परिसमाप्तिः इति वयं वदामः। कश्चन शब्दः समुदाये प्रवृत्तः सः अवयवेपि पर्यवसन्नः भवति। अवगतं वा? इदानीं तत्र जलमानय इति वदामि, तडागात् जलमानय इति वदामि। तडागशब्दः मया प्रयुक्तः। तडागे तावत् 1000 बैरल् परिमितं जलं विद्यते। जलशब्दस्य तत् सः सर्वोऽपि अर्थः किल। तर्हि जलमानय इत्युक्ते सः किम् आनयत्? सम्पूर्णं तडागस्थं जलं तावत् एकस्मिन् पात्रे आनयेत्। तत् सः तथा करोति वा? तस्मात् एकम् अवयवं जलम् आहृत्य ददाति। तर्हि तत्र यद्यपि जलशब्दस्य सम्पूर्णतडागस्थजले शक्तिः विद्यते तथापि समुदाये प्रवृत्तः सः जलशब्दः अवयवे परिसमाप्तः भवति, समाप्तिमेति। तद्वत् सः किं चिन्तयति? पच्युधातुः समुदाये प्रवृत्तः अवयवेपि तस्य परिसमाप्तिः भवितुमर्हति, तर्हि मणवाळः वृक्षं पचति इत्यपि भवति इति सः पृच्छति। तदर्थं तादृश किम् अपप्रयोगं निवारयितुं सः वदति, ननु पच्युधातुः जलसेचनवाचकः साक्षात् न तादृशजलसेचनादीनां जलसेचनादि अनेक अवयव विशिष्टत्वेन समूहपरः एव सः। ननु सः शब्दः समूहपरः, समूहद्वारा एव तव अन्वयः, तव ग्रहणं तावत् इदानीं तावत् सर्वेषां कृते TVS द्वारा किं छात्रवृत्तिः दीयते इति अयं किं तर्हि ममैव किल छात्रवृत्तिः दीयते, अहं साक्षात् तत्र गत्वा स्वीकरोमि इत्युक्ते ते किं वदेयुः? थ्रू कालेज् ओन्लि इति वदेयुः किल। तद्वत् समूहद्वारा एव वाच्यत्वं तव वाच्यत्वं समूहद्वारा एव तव वाच्यत्वम् अस्तु, परन्तु समूहद्वारा एव वाच्यत्वं। एवं साक्षात् तत्र तावत् कीदृश अपेक्षा विद्यते? साक्षात् वाच्यत्वपक्षे एव पचति इति प्रयोगः। साक्षात् वाच्यत्वं मम नास्ति किल, उनக்கு எனக்கு என்னடா சம்பந்தம்? எல்லாரும் அப்படி தானே, எல்லோரும் நம்ம இங்கே காலேஜில் ஒர்க் பண்ணுறோங்க, என்ன சம்பந்தம் எனக்கும் உங்களுக்கும்? காலேஜ்னு ஒரு செட்டப்பு, அந்த செட்டப்பில் நானும் வேலை பண்ணுறேன், நீங்களும் படிக்கீங்க, ஆனால் தானே முடிஞ்சோன்னே ஆஹா ஆஹா நீங்கள் நானும் நினைக்கக்கூடாது நீயும் நினைக்கக்கூடாது நினச்சிருந்தா அது அத்தியாசம், அது இதா அவ்வளோதான், முடிஞ்சதோ காலம் முடிஞ்சது பண்ணணும். எல்லாம் ட்ரெயினில் ட்ராவல் பண்ணுறோம், முடிஞ்சோடனே இறங்கி போயிட்டு இருக்கோம், பார்த்தா ஞாபகம் இருக்கவங்கள பார்த்தா அப்படின்னு சொன்னோம், அவ்வளோதானே. அந்த ரூமில் உட்காந்துருந்தோமே அது மாதிரி சொல்கிறாரு அவர். அஜா எங்கெங்கோ போதில்லை நமக்கு. யதா பச்சேஹே உதகசேச்சனாதயோவயவாः ததா தேஷாமப்யவயவாः तेपि समूहरूपेणैव धातुवाच्याः। यस्तु क्षणावच्छिन्न तद्रूपो वयवः स तु न धातुवाच्यः। अवगतं वा? क्षणावच्छिन्नः तद्रूपः अवयवः। क्षणावच्छिन्नः इत्युक्ते अयं तावत् अधिश्रयणं तावत् निमेषावच्छिन्नः। अधिश्रयणस्य यः ये अवान्तरव्यापारः ते तावत् क्षणावच्छिन्नाः। तेषां ग्रहणम् इदानीं मया இப்படி ஸ்லோ மோஷனில் போட்டு பார்த்தான், ஏதோ போகும்போது இப்படி சொரிஞ்சான்டா, உடனே ஓஹோ மூக்கு சொரியும் பார்க்க வியாபாரத்தில் அங்கம் போல அப்படின்னு நினச்சிட்டான். சந்தியாவந்தம் பண்ணி வைக்கும்பொழுது இப்படி சின்ன குழந்தைங்களுக்கு பண்ணி வைப்போம், பண்ணிட்டே இருப்பான், நமக்கு எதுவும் அறிஞ்சால் அவனும் பாவம் போல தான் இருப்பான். அது மாதிரி यस्तु क्षणावच्छिन्नः तद्रूपः अवयवः स तु न धातुवाच्यः किन्तु अवयवसमूहात्मना एव। समूहवाचकः केवलसमूहवाचकः न तादृश अवयवविशिष्टसमूहात्मना एव वाचकः। आश्रितक्रमरूपत्वात् तद्वाच्यस्य तद्वाच्यः इत्युक्ते धातुवाच्यः यः अर्थः विद्यते सः व्यापारः। நான் என்னைக்காவது புல்லிங்கம் சொன்னால் வியாபாரம்னு வாங்கிக்கோ, ஸ்திரீலிங்கம் சொன்னால் கிரியான்னு வாங்கிக்கோ. ஆசிரித धातुवाच्यः यः व्यापारः सः कथमस्ति? आश्रितक्रमरूपः अस्ति।
आश्रितः क्रमः येन सः आश्रितक्रमः आश्रितक्रमरूपः எப்படி வரலாம் ரூப சப்தத்துக்கு எப்படி அன்வயம் பண்ணலாம் சொல்லி பார்க்கலாம். आश्रितक्रमः रूपम् अस्य अस्ति इति आश्रितक्रमरूपः तदेव तस्य धात्वर्थस्य धातोः न धात्वर्थस्य स्वरूपं तत् धात्वर्थः सत्यं धात्वर्थः किं रूपः विद्यते तत्र आश्रितक्रमरूपः विद्यते इत्युक्ते अवान्तरव्यापाराः तेषां व्यापाराणां क्रमः एवञ्च क्रमविशिष्ट अवयवान् आश्रित्य एव सः कः विद्यते सः अर्थः कः अर्थः धातुवाच्यः अर्थः आश्रितक्रमरूपत्वात् तद्वाच्यस्य इत्युक्ते तद्वाच्यः धातुवाच्यः किं रूपः आश्रितक्रमरूपः धातुवाच्यस्य आश्रितक्रमरूपत्वात् एनद् क्रमरूपत्वात् अवयवसमूहात्मना एव सः वाच्यः मुन्नाडि अन्वयम् मुन्नाडि सोन्नारडा सतु न धातुवाच्यः किन्तु अवयवसमूहात्मना एव वाच्यः किं कारणम् इति पृष्टे तद्वाच्यस्य धातुवाच्यस्य आश्रितक्रमरूपत्वात् अवगतं वा एवञ्च सदसद्रूपा क्रिया न सद्विषयेन्द्रियग्राह्या क्रिया कथं विद्यते सदसद्रूपा क्रिया सद्रूपापि विद्यते असद्रूपापि विद्यते न असद्रूपा न वस्तुतः व्यापारः तत्र समूह धातुवाच्यः कः समूहः कथम् अनेक अवयवविशिष्टः एवञ्च साक्षात् अवयवस्यापि वाच्यत्वं नास्ति अवयवान् त्यक्त्वा समूहस्यापि साक्षात् वाच्यत्वं नास्ति एवञ्च तदेव अनेन व्याख्यात्रा किमित्युच्यते सदसद्रूपा क्रिया कथं विद्यते सद्रूपापि विद्यते असद्रूपापि विद्यते तद्विषये इतोपि किञ्चित् वक्तव्यं विद्यते स्मर्तव्यं विद्यते क्रिया न सद्विषयेन्द्रियग्राह्या इत्युक्ते इदम् इन्द्रियं कथं विद्यते सदिन्द्रियं विद्यते किं चक्षुः सदिन्द्रियं श्रोत्रं सदिन्द्रियं घ्राणं सदिन्द्रियं त्वक् सदिन्द्रियं रसना सदिन्द्रियं सदिन्द्रियग्राह्यः विषयः कथं स्यात् सोऽपि सत् स्यात् सन् स्यात् सः यतः इन्द्रियं सत् अतः तदिन्द्रियस्य विषयः अपि कथं स्यात् सन् स्यात् अवगतं वा इदानीं विषयः कथम् अस्ति सदसद्रूपः अस्ति सदसद्रूपत्वम् इत्युक्ते समूहात्मना सह असत् अवयवात्मना तावत् सः सत् इत्युक्ते सत् इत्युक्ते क्रमशः अवयवशः अनुमातुं शक्या किल अवयवशः प्रतीतिविषयः इत्युक्ते अनुमातुं शक्या किल புரியுதா அப்படின்னா அவர் நினச்சுட்டுருக்கணும் சத்வம் அசத்வம் एवञ्च सद्रूपा क्रिया न सद्विषयेन्द्रियग्राह्या तदुक्तं न उक्तं क्रमात् सदसतां तेषाम् आत्मना न समूहिनः सद्वस्तु विषयैर्यान्ति सम्बन्धं चक्षुरादिभिः वाक्यवदीयं चक्षुरादिभिः सद्वस्तु विषयैः इत्युक्ते सन्ति वस्तूनि विषयाः येषां ते सद्वस्तु विषयाः के ते चक्षुरादयः चक्षुरादिகள் எப்படி இருக்குன்னா எனக்குப்பா பொருள் இருந்ததுன்னா நான் சொல்லுவேன் இல்லாட்டினா என்னால் சொல்ல முடியாது எப்படி தெரியுது அப்படின்னா ஏண்டா பிரத்யக்ஷத்துக்கு நீ என்ன பிரமாணம் கொடுத்தா விஷயேந்திரிய சன்னிகர்ஷா சொன்னியா இல்லையா विषयेन्द्रिय सन्निकर्षः इति स्यात् तर्हि विषयः स्यात् तदानीमेव किं भवति सन्निकर्षः स्यात् इन्द्रियार्थ सन्निकर्षजन्यं ज्ञानं प्रत्यक्षम् इत्युक्ते इन्द्रियमपि स्यात् अर्थोपि स्यात् तदानीमेव उभयोः सन्निकर्षः तर्हि चक्षुरिन्द्रियं कथम् अस्ति एतानि इन्द्रियाणि कथं सन्ति इति पृष्टे किम् उक्तं सद्वस्तु विषयाणि कथं सन्ति
சந்தி ச தானி வஸ்தூனி ச சத்வஸ்தூனி சத்வஸ்தூனி விஷயாக ஏஷாம் தேன்னு வச்சுன்னா புல்லிங்கமாக இருந்தால் சத்வஸ்து விஷயா இல்லை சக்ஷுரா தயா புல்லிங்கம் சக்ஷுராதிபிகி இருக்குது சாரி சக்ஷுராதிபிகி வந்து இது தானே திருத்தியா பகோச்சனம் தானே அது நபும்சகலிங்கத்துக்கு கூட வரலாம் சக்ஷுராதி சக்ஷுராதினி சக்ஷுராதீனி சக்ஷுராதி சக்ஷுராதினி சக்ஷுராதீனி தினா சக்ஷுராதிபியாம் சக்ஷுராதிபிஹி நபும்சகலிங்கம் கூட வரலாம் அப்போ நீ நபும்சகலிங்கம் மாற்றிக்கோ சந்தி ச தானி வஸ்தூனி ச சத்வஸ்தூனி சத்வஸ்தூனி விஷயாக ஏஷாம் தானி சத்வஸ்து விஷயானி தைஹி சத்வஸ்து விஷயைஹி एवञ्च किमर्थं सः वदति अहं तावत् मम चक्षुरिन्द्रियेण चलनं दृष्टवान् पूर्वम् अस्माभिः तथैव व्याख्यातं तत्र खण्डक्रियाः अहं दृष्टवान् तदु किं कार्यम् इत्युक्ते सा क्रिया कथम् अस्ति इति पृष्टे सा तावत् सद्रूपा नास्ति क्रिया इत्युक्ते एव सा कथं भवति सदसद्रूपा एव तीर्मानमायितः क्रिया इत्युक्ते सा कथं सदसद्रूपा एव यदि सदसद्रूपा काचन तर्हि सद्वस्तुविषयैः इन्द्रियैः ग्राह्या न अप्पडिनु सिद्धान्तं उच्यते सद्वस्तुविषयैर्यान्ति सम्बन्धं चक्षुरा न यान्ति न इत्यस्य तत्र अन्वयः के सद्वस्तुविषयैः चक्षुरादिभिः साकं सम्बन्धं न यान्ति अवगतं केन यान्ति समूहिनः सम्बन्धं न यान्ति समूहिनः इत्युक्ते समूहः येषां सन्ति इति समूहिनः इत्युक्ते अवयवाः समूहिनः इत्युक्ते अवयवाः क्रमात् सदसतां तेषाम् आत्मना हेतोः इति स्यात् अहम् इदानीं पाठयामि तेषां क्रिया तेषां व्यापाराणां कीदृशां सदसतां व्यापाराः कथं सन्ति सद्रूपाः अपि सन्ति असद्रूपाः अपि सन्ति सद्रूपाः इत्युक्ते इन्द्रिय तत्र इन्द्रियादिकम् अविचार्य केवलं तत्र सत्त्वं विद्यते असत्त्वं विद्यते इति अवधेयं तदानीमेव असत्वादेव विषयत्वं नास्ति इति वक्तुं शक्यते इन्द्रियங்களை நீ வாங்க வேண்டாம் इन्द्रियाणाम् अयं स्वभावः अस्ति सद्वस्तु विषयत्वमेव इदं सद्वा असद्वा इति तावत् पृथक् आलोचनं कर्तव्यम् इदम् इत्युक्ते क्रियाः कथं सन्ति इत्युक्ते इदानीम् तेषां सदसतां कथं सन्ति सदसद्रूपाः सन्ति इदानीं पश्यन्तु सः तावत् कोऽपि व्यापारः भवतु केवल अवयवः न भवति कस्यचित् समूहस्य अयम् अवयवः इति यदि काञ्चन क्रियां वयं निर्दिशामः तस्याः अपि क्रियायाः अन्ये केचन अवयवाः भवेयुः एवञ्च अनवस्था एवञ्च अस्माभिरेव किञ्चित् सङ्कल्प्य नामला ஒரு இடத்துல अनवस्था प्रसंगात् यदि अनवस्था स्यात् तर्हि लोकव्यवहारः न स्यात् அப்போ இதோட நிறுத்துக்கூடா மைக்ரோ செகண்டோடு நிறுத்துக்கூடா ரொம்ப கீழே மைக்ரோன்னு போகாதடா அப்படின்றான் மேக்ரோன்னு ஒன்று வந்திருக்கா இல்லையா மைக்ரோக்கு இல்லை மேக்ரோன்னு ஒன்று இருக்கா ஓ மேக்ரோ பெருசா அப்போ மேக்ரோ அதுக்கு கீழே மைக்ரோ அதுக்கு கீழே பீக்கோவா நானோ வந்திருக்கு கரெக்ட் நானோ வந்திருக்கு நானோக்கு கீழே பீக்கோவா அது கீழே இன்னும் போகல எனக்கு தெரியல சார் எனக்கு தெரியல என்னன்னா இல்லை இவங்க அந்த சாதனங்கள் வந்திருக்காது அதானே அது பெரிய சாதனம் வந்திருக்காது ஓகே அதனால் என்னென்னா ஏன் தெரியுமா நான் இதானிம் மயா கதன வேளாயாம் கிமுக்தம் அவயவாக சத்ரூபாக இது உக்தம் கில
सद्रूपत्वेन ये अवयवाः अस्माभिः गृह्यन्ते ते अपि असद्रूपाः किं कारणम् इत्युक्ते ते अपि समूहरूपाः एव भवेयुः अवयवानामपि एवञ्च निरूपकभेदेन अवयवानामपि समूहत्वमपि भवति कदाचित् अवयवत्वमपि भवति लिया एवञ्च किं जातं ते सर्वेपि कथं सन्ति सदसदात्मानः सदसद्रूपाः क्रमात् सदसतां तेषाम् आत्मना न समूहिनः तेषां सदसदाम् आत्मना समूहिनः ते सद्वस्तुविषयैः चक्षुरादिभिः सम्बन्धं न यान्ति सद्वस्तुविषयैः तत्र भवतु इदानीं सम्बन्धं न यान्ति इदानीं क्रमात् सदसतां तेषाम् आत्मना इति आत्मना शब्दस्य कुत्र अन्वयः इति अनन्तरम् अहं वदामि अत्यन्तापरिदृष्टेति भाष्यस्यापि अवयवरूपेण समूहात्मना च अदृष्टा सूपर् अदा व्याख्यातावनोड्रदु पूर्वम् अस्माभिः किं दृष्टं मूले अत्यन्तापरदृष्टा इत्यस्य पिण्डीभूतत्वेन निदर्शयितुम् अशक्या अवयवशः तावत् प्रतीतिविषया इति उक्तं परन्तु प्रतिपादन जोर् विद्यते किल तत्र वयं किं चिन्तयामः पूर्वं तावत् प्रत्यक्षविषया अवयवशः प्रत्यक्षविषया न भवति परन्तु पिण्डीभूतत्वेन प्रत्यक्षविषया भवति इत्येव अस्माकं मनसि प्रतीतिः स्यात् परन्तु व्याख्याकारः किं व्याख्यातवान् इत्युक्ते प्रतीतिविषया भवति इत्युक्ते तत्र अनुमितिरूपप्रतीतिरूपविषया एव भवति इति तथा उक्तं तथा उक्तम् अत्र अयं वदति अत्यन्तापरदृष्टा इति भाष्यस्यापि पश्यतु पिण्डीभूतायाः एव निदर्शयितुम् अशक्यत्वम् इति मूलकारः उक्तवान् किल सः वदति पिण्डीभूता वा भवतु अवयवरूपा भवतु यस्याः कस्याः अपि किं ज्ञानविषयत्वम् इत्युक्ते विशिष्य प्रत्यक्षविषयत्वं नैव भवति इत्येव भाष्यस्यापि तात्पर्यम् इति व्याख्याता अत्यन्तापरदृष्टेति भाष्यस्यापि अवयवरूपेण समूहात्मना च इति अदृष्टा इत्यर्थः दृष्टेत्येवार्थः एवञ्च कदापि क्रिया प्रत्यक्षविषया नास्ति किं रूपा क्रिया सदसद्रूपा एव एवञ्च समूहम् अवयविनं व्यापारम् आधारीकृत्य व्यापारं यदि कञ्चन स्वीकुर्मः तदानीं तत्र निरूपकाः अवयवाः केचन भवेयुः तान् अवयवभूतान् व्यापारान् यदि स्वीकुर्मः तर्हि तेपि कथं भवेयुः स्वनिरूपकांश्चन आदाय तेपि समूहाः भवितुमर्हन्ति अत एव वर्तमाने लट् इति सूत्रे भाष्ये अस्ति वर्तमानकालः परन्तु आदित्यगतिवत् नोपलभ्यते इत्युक्तं तस्य प्रत्यक्षेण इति शेषः वदति अस्ति वर्तमानकालः अस्ति परन्तु आदित्यगतिवत् नोपलभ्यते अवगतं वा तदेव किल परन्तु आदित्यगतिवत् नोपलभ्यते वर्तमानकालः विद्यते परन्तु आदित्यगतिवत् न उपलभ्यते कः सः अभिप्रायः आदित्यस्य गतिः नाम गमनक्रिया इदानीं चन्द्रवत् मुखं न उपलभ्यते इत्युक्ते चन्द्रः यथा नोपलभ्यते तद्वत् मुखमपि नोपलभ्यते इत्यर्थः सः पृच्छति कश्चन अध्यापकः छात्रं पृच्छति किं जातम् अद्य प्रातः प्रभृति सायङ्कालपर्यन्तम् अथवा एकदिनं समूहं दिनं न दृष्टवान् ओ अद्य अमावास्या वा चन्द्रः न भवति किल अत एव तव मुखमपि न दृष्टवान् इति वदति तद्वत् कालः अस्ति परन्तु आदित्यगतिः यथा वा नोपलभ्यते तद्वत् कालोपि नोपलभ्यते इति वदति अवगतं वा
तर्हि पश्यतु परन्तु आदित्यगतिवत् नोपलभ्यते वर्तमानकालः विद्यते वा पुरुषा पुरीलिया आदित्यगतिः यथा वा न उपलभ्यते यथा वा न ज्ञायते सूर्यस्य गमनं यथा न ज्ञायते सूर्यस्य गमनं वयं यथा वा न जानीमः तद्वत् कालः अपि न ज्ञायते अस्ति कालः परन्तु न ज्ञायते आदित्यस्य गतिः अस्ति परन्तु न ज्ञायते इति भाष्यस्य तात्पर्यं पङ्क्तितात्पर्यं तदेव तत्र अस्माकं संशयः किमर्थम् एवं वदति यदि गतिः सर्वथा नोपलभ्यते यदि कालः अपि यदि सर्वथा नोपलभ्यते उपलब्धिः नाम ज्ञानं यदि सर्वथा शास्त्रकार उपलब्धिன்னு சொல்லி பழக்கமாயிடுது அதான் यदि न ज्ञायतेன்னு சொன்னால் அந்த சுவாரஸ்யம் வர மாட்டேங்குது அது வேறு ஒன்றும் இல்லை இந்த சாஸ்திர சைலி வந்ததுக்கப்புறம் அந்த எங்கேயாவது நான் அவகச்சாமகன்னு சொல்கிறோமான்னு நான் இல்லை நான் உபலபியதே நான் பிரதீயதே தான் சொல்லணும் நீ இந்த வார்த்தையெல்லாம் போட்டால் உன்னை வேறு கேட்டுருவா என்ன இப்போ தான் சாஸ்திரம் படிக்க வந்திருக்கேன்னு கேட்டுருவா இது வேறு ஒன்று இதெல்லாம் ஒரு அடையாளம் यदि आदित्यगतिः न ज्ञायते न उपलभ्यते यदि कालः अपि न उपलभ्यते तर्हि कथं तस्य व्यवहारः आदित्यः गच्छति उदेति व्यवहारः यदि कश्चन पदार्थः सर्वदा न ज्ञायते तर्हि व्यवहारः कथं तर्हि अनुमानम् एवं भवति यदि यतः व्यवहारः अस्ति ततः तद्विषयकज्ञानमस्ति इति स्वीकर्तव्यम् अवगतं वा तर्हि भाष्यकारः किमर्थम् आदित्यगतिः अपि नोपलभ्यते कालः अपि नोपलभ्यते इति कथं हठात् वदति वा इति पृष्टे व्याख्याकारः वदति तत्र प्रत्यक्षेण इति शेषः तर्हि अस्ति वर्तमानकालः यथादित्यगतिर्नोपलभ्यते प्रत्यक्षेण तद्वत् कालः अपि प्रत्यक्षेण नोपलभ्यते कालरूपः पदार्थः अनुमितिगम्यः एव तद्वत् क्रियारूपपदार्थः अपि अनुमितिगम्यः एव तत्र तर्हि सर्वथा क्रिया तावत् अनुमितिविषया एव पिण्डीभूता वा भवतु अवयवभूता वा भवतु सर्वापि सदसद्रूपा एव इति कारणात् सर्वापि क्रिया प्रत्यक्षविषया नास्त्येव अतः कदाचित् पिण्डं कृत्वा प्रदर्शयितुम् अहं शक्नोमि इति वत् विद्यते किल तथा भाष्यस्य कस्य भाष्यस्य क्रियानामेयमत्यन्तापरिदृष्टा न हि पिण्डीभूता निदर्शयितुं शक्या इत्युक्ते पिण्डीकरणमेव अशक्यं पिण्डीकृते दर्शनयोग्यम् इति तादृश अभिप्रायः नास्ति अस्ति वर्तमानकालः परन्तु आदित्यगतिवन्नोपलभ्यते इत्युक्तं तस्य प्रत्यक्षेणेति शेषः समापयामः श्रीगुरुभ्यो नमः